देव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। ओम श्री राधा कृष्णाभ्याम नमः। श्रीमद्भागवते प्रथम स्कंधे अथ एकादशो अध्यायः। सूत उवाच आनर्तान् स उपव्रज्य स्ववृद्धान् जनपदान् स्वकान् दधमौ दर्वरं तेषां विषादं समयन्निव स उच्चकासे धवलोदरोदरो अप्युरुक्रमस्याधर्षोणशोणिमा दाध्यमायमानः करकञ्जसम्पुटे यथाब्जषण्डे कलहंस उत्स्वनः तमुपसृत्य निनदं जगद्भयभयावहं प्रत्युद्ययुः प्रजाः सर्वा भरतदर्शनलालसाः तत्रोपनीतवलयो रविर्दीपमिवादृताः आत्मा रामं पूर्णकामं निजलाभेन नित्यदा प्रीत्युत्फुल्लमुखाः प्रोचुर्हर्षगद्गदया गिरा पितरं सर्वसुहृदं वितारमिवार्भकाः नताः स्मृतेनाथ सदाङ्घ्रिपङ्कजं विरञ्च वैरिञ्च सुरेन्द्रवन्दितं परायणं क्षेममिहेच्छतां परं न यत्र कालः प्रभवेत् परः प्रभुः भवायनस्त्वं भविष्वभावन् त्वमेव मातार्थ सुहृत्पतिः पिता त्वं सद्गुरुर्नः परमं च दैवतः यस्यानुवृत्त्या कृतिनो बभूविम् अहो सनाथा भवता स्म यद्वयं त्रैवेष्टपानामपि दूरदर्शनं प्रेम स्मित स्निग्धनिरीक्षणाननं पश्येम रूपं तव सर्वसौभगं यर्हम्बुजाक्ष पप्पससारभो भवान् यर्हम्बुजाक्षापससारभो भवान् कुरून्मधून्वाथ सुहृद्दिद्रक्षया तत्राब्धकोटिप्रतिमः क्षणो भवेत् रविं विना क्षणोर्विनस्तवाच्युत इति चोदीरता वाचः प्रजानां भक्तवत्सलः शृण्वानोऽनुग्रहं दृष्ट्या वितन्वन् प्राविशत् पुरीं मधुभोजदशार्हार्हर कुकुरान्धकवृष्णिभिः आत्मतुल्यबलैर्गुप्तां नागैर्भोगवतीमिव सर्वर्तु सर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैर्व्रतपद्माकर्षीयं गोपुरद्वारमार्गेषु कृतकौतुकतोरणां चित्रध्वजपताकाग्रैरन्तः प्रतिहतातपां सम्मार्जितमहामार्ग रथ्यापणकचत्वरां सिक्तां गन्धजलैरुक्तां फलपुष्पाक्षताङ्कुरैः द्वारि द्वारि ग्रहाणां च दध्यक्षतफलेक्षुभिः अलङ्कृतां पूर्णकुम्भैर्बलिभिर्धूपदीपकैः निशम्य प्रेष्ठमायान्तं वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च साम्बो सुतः प्रहर्षवेगोच्छ्वसित शयनासनभोजनाः वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः ससुमङ्गलैः शङ्खतूर्यनिनादेन ब्रह्मघोषेण चादृताः प्रत्युज्जग्मुरथैर्हृष्टाः प्रणयागतसाध्वसाः वारमुख्याश्च सतशो यानैस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भातक
कपोलवदन श्रिया लसत्कुण्डलनिर्भात कपोलवदन श्रियः नटनर्तकगन्धर्वाः सूतमागधवन्दिनः गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च भगवांस्तत्र बन्धूनां पौराणम् अनुवर्तिनां यथा विद्युपसंगम्ये सर्वेषां मानमादधे प्रह्वाभिवादनाश्लेष करस्पर्शस्मिते क्षणैः आश्वास्य चाश्वपाकेभ्यो वरश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः सदारैः स्थविरैरपि आशीर्भिर्युज्यमानो अन्यैर्वन्दिभिश्चाविशत्पुरं राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः हर्माण्ड्यारुरुहुर्विप्र तदीक्षणमहोत्सवाः नित्यं निरीक्षमाणानां यदपि द्वारकौकशां नैव तृप्यन्ति हीदृशः श्रियो धामाङ्गमच्युतं श्रियो निवास्यो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकपालानां सारङ्गाणां पदाम्बुजं सितात्पत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पथिः पिसङ्गवासा वनमालया बभौ घनो यथार्कोडुपचापवैद्युतैः प्रविष्टस्तु गृहं पित्रोः परिष्वक्तः स्वमातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा ताः पुत्रमङ्कमारोप्य स्नेह स्नुतपयोधराः हर्षविह्वलितात्मानः शिशिचूर्णेत्रैर्जलैः अथाविशत् स्वभवनं सर्वकाममनुत्तमं प्रासादायत्र पत्नीनां सहस्राणि च षोडश पत्न्यः पतिं प्रोष्य गृहानुपागतं विलोक्य सञ्जातमनो महोत्सवाः उत्तस्थोरारात् सहसासनाशयात् शाकम्भृतैर्व्रीडितलोचनाननाः तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरे पतित निरुद्धमप्यास्त्रबदम्बुनेत्रयोर्विलज्जतीनां भृगुवर्यवैक्लवात् यद्यप्यसौ पार्श्वगतो रहो गतः तथापि तस्याङ्घ्रियुगं नवं पदे पदे काविर्मेत तत्पदात् चलापि यच्छीर्ण जहाति कर्हिचित् एवं नृपाणां चितिभारजन्मना मक्षौहिणीभिः परिवृत्त तेजसां विधाय वैरं श्वसनो यथानलं मिथो बधेनो परतो निरायुधः स एष नरलोकेऽस्मिन् अवतीर्णः स्वमायया रेमे स्त्री रत्नकूटस्थो भगवान् प्राकृतो यथा उद्दामभावपिशूनां लवल्गुहास व्रीडावलोकनिहितो मदनोऽपि यासां सम्मुह्य चापं जहात् प्रमादोत्तमास्ता यस्येन्द्रियं विमथितुं कुहकैर्नसेकुः
तन्मयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्याप्रणवानं यतो बुधः एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मा स्थैर्यथा बुद्धिस्तदाश्रया तं मे निरेवला मूढाः स्त्रैणं चानुव्रतं रहः अप्रमाणविदो भर्तुर् ईश्वरं मतयो यथा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारकाप्रवेशो नाम 11 अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 12 अध्यायः। शौनक उवाच अश्वत्थाम्नोपसृष्टेन ब्रह्मशिष्णोरुतेजसा उत्तरायाः तो गर्भ ईशेना जीवितः पुनः तस्य जन्म महाबुद्धेः कर्माणि च महात्मनः निधनं च यथैवासीत् सप्रेत्य गतवान् यथा तदिदं श्रोतुमिच्छामो गदितुं यदि मन्यसे ब्रूहि नः श्रद्धानानां यस्य ज्ञानमदाच्छुकः। श्रुत उवाच अपि पलद्धर्मराजः पितृवद् रञ्जयन् प्रजाः निःस्पृहः सर्वकामेभ्यः कृष्णपादाब्जसेवया सम्पदः कृतवो लोका महिषी भ्रातरो मही जम्बूद्वीपाधिपत्यं च यशश्च त्रिदिवं गतं किं ते कामाः शूरस्पार्हा मुकुन्द मनसो द्विजाः अधिजर्हुर्मुदं राज्ञः क्षुधितस्य यथेतरे मातुर्गर्भगतो वीरः स तदा भृगुनन्दन ददर्श पुरुषं कञ्चिन् दह्यमानोस्त्रितेजसा अङ्गुष्ठमात्रममलं स्फुरत्पुरटमौलिनम् अपि च दर्शनं श्यामं तडिद्वाससमच्युतं श्रीमद्दीर्घचतुर्बाहुं तप्तकाञ्चनकुण्डलं छतजाक्षं गदापाणिम् आत्मनः सर्वतो दिशं परिभ्रमन्तमुल्काभां भ्रामयन्तं गदां मुहुः अस्त्रतेजः स्वगदया निहारमिव गोपतिः विधमन्तं सन्निकर्षे पर्येक्षत का इत्यसौ विधूय तद्मेयात्मा भगवान् धर्मगुविभुः मिषतो दशमासस्य तत्रैवान्तर्दधे हरिः ततः सर्वगुणोदर्के सानुकूलग्रहोदये यज्ञे वंशधरः पाण्डोर्भूयः पाण्डुरिवौजसा तस्य प्रीतमना राजा विप्रैर्धौम्यकृपादिभिः जातकं कारयामास वाचयित्वा च मङ्गलं हिरण्यं गां महीं ग्रामान् हस्त्यश्वान्नपतिर्वरान् प्रादाश्वन्नं च विप्रेभ्यः प्रजातीर्थे सतीर्थवित् तमूचुर्ब्रह्मणास्तुष्टा राजानं पश्रयान्वितम् एष ह्यस्मिन् प्रजातन्तौ
पुरूणां पौरवर्षभ दैवेन प्रतिघातेन शुक्ले संस्थामुपेयुषु रातो वो नुग्रहार्थाय विष्णुना प्रभविष्णुना तस्मान्नाम्ना विष्णुरात् इति लोके बृहच्छ्रवाः भविष्यति न सन्देहो महाभागवतो महान्। युधिष्ठिर उवाच अप्येष वंश्यान् राजर्षीन् पुण्यश्लोकान् महात्मनः अनुवर्तिताश्विद्यशसा साधुवादेन सत्तमाः। ब्राह्मणा ऊचुः पार्थ प्रजाविता साक्षाद् इक्ष्वाकुरिव मानवः ब्रह्मण्यः सत्यसन्धश्च रामो दाशरथिर्यथा एष दाता शरण्यश्च यथा ह्यौषि नरः शिभिः यशो वितनिताश्वानां द्योष्यन्तिरिव यज्वनां धन्विनां गृणीरेष तुल्यश्चार्जुनयोर्द्वयोः हुताश इव दुर्धर्षः समुद्र इव दुस्तरः मृगेन्द्र इव विक्रान्तो निषेव्यो हिमवानिव तितिक्षुर्वसुधेवासौ सहिष्णुः पितराविव पितामह समः साम्ये प्रसादे गिरिशोपमः आश्रयः सर्वभूतानां यथा देवो रमाश्रयः सर्वसद्गुणमाहात्म्ये एष कृष्णमनोव्रतः रन्तिदेव इवोदारो ययातिरिव धार्मिकः धृत्या बलिसमः कृष्णे प्रहराद इव सदग्रहः आहर्तैषो स्वमेधानां वृद्धानां पर्युपासकः राजर्षीणां जनयिता शास्ताचोत्पथगामिनीं निगृहीता कलेरेश भुवो धर्मस्य कारणात् तक्षकादात्मनो मृत्युं द्विजपुत्रोपसर्जितात् प्रपत्स्यत उपश्रुत्य मुक्तसङ्गः पदं हरेः जिज्ञासितात्मयाथात्म्यो मुनेर्व्याससुतादशौ हित्वेदं नृपगङ्गायां यास्यत्यद्धा कुतो भयम् इति राज्ञ उपादिश्य विप्राजातककोविदाः लब्धापचितयः सर्वे प्रतिजग्मुः स्वकान् गृहान् स एष लोके विख्यातः परीक्षिदिति यत्प्रभुः गर्भे दृष्टमनुध्यायन् परीक्षेत निरेष्विः स राजपुत्रो वव्रधे आसु शुक्ल इवोडुपः आपूर्यमाणः पितृभिः काष्ठाभिरिव सोन्वहं यक्ष्यमाणो स्वमेधेन ज्ञातिद्रोहजिहासया राजा लब्धधनो दध्या वन्यत्र करदण्डयोः तदभिप्रेतमालक्ष्य भ्रातरोच्युतचोदिताः धनं प्रहेणमा जहरुः रुदीच्यां दिशि भूरिशः तेन संभृतसंभारो धर्मपुत्रो युधिष्ठिरः बाजिमेधस्त्रिभिर्भीतो यज्ञैः समयजद्धरिम् आहूतो भगवान् राज्ञा याजयित्वा दुजैर्नृपम् उवास कतिचिन्मासान् सुहृदां प्रियकाम्यया ततो राज्ञा वनुज्ञातः कृष्णया सह बन्धुभिः ययौ द्वारवतीं ब्रह्मन् सार्जुनो यदुभिर्व्रतः।
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कंधे नैमिषीयोपाख्याने परीक्षिज्जन्माद्य उत्कर्षो नाम 12वां अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदं तुभ्यमेव समर्पयेत्।